गौरव सम्मान हृदि वन्दे नवभारतं गौरव सम्मान हृदि वन्दे नवभारतं भ्रातरं मातरं वन्दे नवभारतं भ्रातरं मातरं वन्दे नवभारतम् कदापि न न्यूनता उन्नति सदा भवेत् कदापि न न्यूनता उन्नति सदा भवेत् श्रद्धामय मानसं यत्न सर्वथा भवेत् श्रद्धामय मानसं यत्न सर्वथा भवेत् साकं सङ्गच्छध्वं वन्दे नवभारतं भ्रातरं मातरं वन्दे नवभारतं भ्रातरं मातरं वन्दे नवभारतं देशदिवसः स्मरयति यत् अस्माकं पूर्वजाः स्वराज्याय स्वाधीनतायै प्राणानपि त्यक्तवन्तः। योगेन आरोग्यं शुद्धस्वस्थभारतं योगेन आरोग्यं शुद्धस्वस्थभारतं कार्यदक्षतास्माकं भावजागृति भवेत् कार्यदक्षतास्माकं भावजागृति भवेत् बलशाली सुन्दरं बलशाली अस्माकं पाठशालायाः प्रधानाचार्याय प्रभाकर अण्णाजी महोदयाय व्यासपीठे आमन्त्रितं करोमि। अधुना आगामी सञ्चलनस्य सूत्रे अहं वैदिक सेनाध्यक्षः अविरतं ददामि। प्राचीनमतः संस्कृति संपन्नः च राष्ट्रमस्ति। अस्माकं भूमिः ऋषिभूमिः कर्मभूमिः त्यागभूमिः च अस्ति। सहस्राब्दानाम् इतिहासे भारतं विविधविज्ञानकालासु अग्रगण्यं जातं, किन्तु अनन्तरं बाह्यशक्तयः अस्माकं सावधानीतं हरन्ति स्म। विशेषतः आङ्ग्लशासनकाले भारतः गुलाम्ये पतितः आसीत्। भारतवासी स्वराज्याय स्वतन्त्रजीवनाय च अतिशयम् आकाङ्क्षति स्म।
एषा आकाङ्क्षा केवलं स्वार्थाय न अपि तु सम्पूर्णराष्ट्रहिताय आसीत्। आङ्ग्लशासनस्य प्रारम्भे भारतीयाः अधिकाराः न्यूनाः कृताः। एवं प्रकारेण सहस्राणां बाह्य आक्रमकानां प्रतिकारं कृत्वा अपि स्वस्य जीवनस्य बलिदानं कृत्वा अपि बहवः सहस्रशः सैनिकाः स्वस्य जीवनस्य बलिदानं दत्त्वा अस्माकं भारतदेशाय स्वातन्त्र्यं दत्तवन्तः। अधुना गीतप्रदर्शनार्थम् अहं छात्रे उपदेशं करोमि। विश्वप्रियो हि देशः विश्वप्रियो हि देशः मम भारतं हि देशः देशः विश्वप्रियो हि देशः वयमस्य विहदविन्दः मम वाटिका हि देशः देशः विश्वप्रियो हि देशः मम भारतं हि देशः देशः विश्वप्रियो हि देशः शैलादिराजराजः गगनस्य सहचरो वै प्रहरीः अस्मदीयः प्राता च अस्मदीयः दीयः विश्वप्रियो हि देशः मम भारतं हि देशः देशः विश्वप्रियो हि देशः क्रौडे विहायमानः यस्मिन् सहस्रनद्यः विलसन्ति वाटिकावलयः विलसन्ति वाटिकावलयः ये प्राप्स्यते ये स्वर्गः स्वर्गः विश्वप्रियो हि देशः मम भारतं हि देशः देशः विश्वप्रियो हि देशः परस्परं हि वैरं मनस्य नास्ति लक्ष्यं परस्परं हि वैरं मनस्य नास्ति लक्ष्यम् आर्या वयं स्वराष्ट्रे मम आर्यवर्तदेशः देशः विश्वप्रियो हि देशः मम भारतं हि देशः देशः विश्वप्रियो हि देशः विश्वप्रियो हि देशः। बहु सम्यक् प्रकारेण गीतं सादरीकरणं कृतवत्यः। अधुना स्वातन्त्र्यदिननिमित्तम् अहं पाठशालायाः प्रधानाचार्याय प्रभाकर अन्नाजी महोदयाय अस्माकं कृते मार्गदर्शनाय निवेदयामि। सर्वेभ्यः प्रणमामः। अहमपि वन्दामि प्रणमामि सर्वेभ्यः। अद्य स्वातन्त्र्यदिनम्। अद्य कृष्णाष्टमी अपि अस्ति, कृष्णस्य जन्मदिनम् अपि अस्ति। योगः अत्र। इदानीं वयं सर्वे पाठशालायां निवसन्ति च अस्माकं जीवनं चरित्रनिर्माणमपि कुर्वन्ति। स्वातन्त्र्यदिनस्य दिने वयं सर्वे अत्र एकत्री भवामः। प्रतिवर्षे पाठशाला एकतपम् आचरितं 12 वर्षाणि।
पाठशालायाः सम्पन्नम्। अस्माकं जीवने विशेष परिवर्तनं भवेत् इति अस्माकं मनसि कामना, अपेक्षा, इच्छा वा। यथा अस्माकं जीवने परिवर्तनम्, उच्च चारित्र्यं भवेत्, तथैव सर्वेषां जीवनमपि, मनुष्य जीवनमपि जगति उत्तमं विकसितं भवेत्। अयं निजपरो वेत्ति गणना लघुचेतसाम् उदारचरिता नान्तु वसुधैव कुटुम्बकम्। इदं श्लोकः संसद भवनस्य समीपे अस्ति। भारतीय संसद भवनं दिल्ली नगरे अस्ति। तत्र अस्माकं प्रतिनिधि, सर्वे प्रतिनिधयः तत्र संचालनं, शासनं कुर्वन्ति। लोकशाही राज्ये भारतदेशे वयं सर्वे राजानः इति मत्वा अस्माकं जीवनम् उच्चतरं भवेत् इति भारतदेशस्य संविधानं वदति। प्रत्येक व्यक्ति राजा इव समाचरेत्। राजा स्वयंभू अस्ति। राजा सर्वगुण संपन्नः अस्ति। राजा शूरः, वीरः, विद्वानः। तस्य जीवने प्रेमळ संबंध अपि वर्तते। सर्वेषां ध्यानं राजा ददाति। सर्वेषां जीवने उत्तमं जीवनं भवेत्। सर्वेषु जीवनेषु शरीरात् प्रभृति इंद्रियाणि मन बुद्धिरपि स्वस्थं भवेत्। स सर्वेषां कृते अन्न वस्त्र निवासमपि उत्तमं भवेत् इति चिन्तां राजा करोति, कारयति च। वयमपि पाठशालायां यद्दिनचर्याम् आचरामः। प्रभाते सत्वरम् उत्थित्वा शुचिर्भूत्वा योगं कुर्मः। योगवर्गे वयं प्रार्थनां, योगिंग, श्रीनमस्कारान्, प्राणायामासनान् अपि वयं कुर्मः। धारणा ध्यानमपि वयं कुर्मः। तस्माद् अस्माकं जीवने अस्माकं शरीरं सुदृढं भवति। इंद्रियाणि अपि सुदृढानि भवन्ति। अस्माकं मनः, अस्माकं बुद्धि अपि सुदृढः, विवेकी भवति। यथा अस्माकं जीवने
चारित्र निर्माणं भवति तथैव अस्माकं कुटुम्बीयानामपि जीवने चारित्र निर्माणं भवति। यत् कार्यम् एवं प्रकारेण चलति तद् राष्ट्रीय कार्यं संस्कृतेः कार्यं मन्यते। अद्य कृष्ण जन्मदिनमपि अस्ति। कृष्णं वन्दे जगद्गुरुं वयं सर्वे प्रतिदिनं वदामः। वसुदेवसुतं देवं कंसचाणूरमर्दनं देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुं। कृष्णः जगतः गुरु। जगति यद्यद् आवश्यकं विचारम् अस्ति तत् कृष्णेन उक्तम्। भगवता कृष्णेन श्रीमद्भगवद्गीता उक्तम्। गीतायां यद्यद् उक्तं तत्तद् मनुष्य जीवने आवश्यकमेव। सर्वांगीण विकासार्थं गीता विचारं गीता ज्ञानम् आवश्यकम्। किं किम् अस्ति गीतायां श्रीमद्भगवद्गीतायाम्? अर्जुनः अस्माकं प्रतिनिधि। अर्जुनः शूरापि तस्य जीवने निराशः आगतः, विषादम् आगतः। तत्समये शिष्यत्वं स्वीकारितवान् अर्जुनः। कस्य शिष्यत्वं? भगवतः योगेश्वरस्य कृष्णस्य शिष्यत्वं स्वीकृतम् अर्जुनेन। अर्जुनः शूरः वीरः आसीत्, बुद्धिमान् अपि आसीत्। तर्हि तस्य जीवने विषादं जातम्। अस्माकं जीवने अपि कदा कदा विषादम् आगच्छति। तत्समये किं कर्तव्यम्? अस्वस्थ जीवने गीता पठितव्यम्, गीता पठनीयम्। गीतायां यद् विचारं दत्तम् अस्माकं जीवने केनापि किंचिदपि न दत्वा न स्वीकरोमि। कष्टेन पुरुषार्थेन अहं मम जीवनं चलामि, उपजीविकां चालयामि इति मत्वा स्वे स्वे जीवने अस्माकं चरितम् अस्माकं उदरभरणं भवेत् इति गीता वदति। कस्मादपि विना कष्टेन न ग्राह्यम्। अहं कर्तुं शक्नोमि, अहं भवितुं शक्नोमि, एवं विचारं गीता माता ददाति। I can do, I can be, एवं गीता वदति। यद्यद् मया कृतं तद् व्यर्थं कदापि नास्ति।
यद्यद् अहं करोमि तस्य फलं निश्चितं भवेत्। यत् सम्यक् कर्मं करोमि तत् सम्यक् परिणामं भवति। यद् विचित्रं कार्यं वयं यदा कुर्मः तदा विचित्रं परिणाममपि भवेत्, निश्चितं भवेत्। तस्मात् बुद्ध्या, विशुद्धया बुद्ध्या वयं विवेकदृष्ट्या अस्माकं जीवने विचारं करणीयं, जीवनस्य विचारं करणीयम्। गीता वदति अस्माकं जीवने साहाय्यं भवति, कार्यं करणीयम् अस्माकम् अधिकारः। कार्यं कर्तुम् अधिकारः एव अस्माकं, न फलस्य अधिकारं भवति। कर्मण्येवाधिकारस्ते मा फलेषु कदाचन इति गीता वदति। कदापि ईश्वरस्य विस्मरणं न भवेत्। यदा विस्मरणं भवति तदा अनिष्टम् अस्माकं जीवने, अनिष्टपरिणामं भवति। अस्माकं जीवनं तस्मादेव ईश्वरादेव अस्ति, तस्य स्मरणं सदा भवेत्। यदा वयं प्रभाते उत्तिष्ठामः तदा ईश्वरं स्मरामः। कराग्रे वसते लक्ष्मी उक्त्वा वयं सर्वे उत्तिष्ठामः। अस्माकं हस्ते पुरुषार्थम् अस्ति। अस्माकं जीवने बुद्धिमपि अस्ति। तेषाम् उपयोगं कृत्वा अस्माकं जीवनं वयं सम्यक् निश्चितं कुर्मः। अस्माकं जीवने वयं समर्थं भवितुं शक्नुमः शरीर रूपेण, इंद्रिय रूपेण, मन रूपेण, बुद्धि रूपेण। तत्र विवेकम् आवश्यकं, सुदृढताम् आवश्यकम् अस्माकं जीवने। जीवनस्य इति कर्तव्यता का अस्ति? स्वस्य अध्ययनं कृत्वा, कः अहम् इति अध्ययनं कृत्वा अस्माकं जीवने स्वाध्याय करणीयम्, स्वाध्ययनं करणीयम्। अस्माकं जीवने भौतिकदृष्ट्या अपि सक्षमं बलवानं वयं भवामः इति निश्चितं कृत्वा कार्यं कुर्मः। पाठशालायां, पाठशाला संस्कारनिकेतन एक वैदिक पाठशाला, चतुर्दशाधिक 200 वर्षात् 12 वर्षाणि वयं तपः कृतम्। अस्माकं जीवने पुरुषार्थम् अस्ति, प्रयत्नम् अस्ति, अभ्यासम् अस्ति। यद्यद् वयं कुर्मः तत्तत् परिणामं यच्छति। अस्माकं जीवने वयं सर्वे जीवामः कुटुम्बरूपेण।
अत्र सर्वेषां सम्बन्धः भ्रातृभगिनी सम्बन्धः कुटुम्ब सम्बन्धः अस्ति। यद् संसद समीपे लिखितम् अयं निजपरो वेत्ति गणना लघुचेतसाम् उदारचरितानान्तु वसुधैव कुटुम्बकम्। यत् तत्र लिखितं तदस्माकं जीवने अपि वयं जीवितुम् इच्छामः। केवलं न इच्छामः, वयं सर्वे जीवामः, प्रयत्नं कुर्मः। पाठशालायाः कार्यं राष्ट्रीय कार्यं, पाठशालायाः कार्यं संस्कृतेः कार्यं, पाठशालायाः कार्यं ईश्वरस्य कार्यमेव। वयं मन्यामहे अस्माकं जीवनम् उच्चतर भवेत्। उच्चतर भवितुं स्वामी विवेकानन्दः उक्तं। किम् उक्तं? We want that education. हमारे जीवन में वह शिक्षण चाहिए जिससे हमारा चरित्र बने। चरित्र बनने का मतलब क्या है? किमस्ति चरित्रम? वयं बलवन्तः भवामः। वयं मनसि सुदृढताम् आनीतव्यः। वयम् अस्माकं बुद्धि विवेकिं कृत्वा अस्माकं जीवने तस्य उपयोगं कुर्मः। अस्माकं जीवने स्वयं निर्भरता, आत्मनिर्भरता आवश्यकी। एतदेव चरित्र निर्माणम्। गीता अपि वदति अस्माकं जीवनं परिपूर्णं भवेत्। परिपूर्णम् अस्ति वा? अस्माकं जीवने वयं न्यूनताम् अनुभवामः, परन्तु यदा वयं पूर्णत्वम् अनुभवामः, ईश्वरः अस्माकं हृदये वसति। तस्य किञ्चिदपि विचारं स्मरणं वयं यदा कुर्मः, तदा एव वयं सर्वे पूर्णताम् अनुभवामः। वयं न भयम् अनुभवामः। अस्माकं जीवने न भ्रमः वर्तते, सम्भ्रमः न कदापि, संशय अपि न। अस्माकं जीवने निश्चिततां धारयित्वा वयं सर्वे जीवामः। पाठशालायां वयं सर्वे प्रतिपलं प्रतिक्षणं जीवामः। प्रतिदिनम् अस्माकं कृते महत्वपूर्णम्। वयं सर्वे गौरवमपि अनुभवामः। वयं सर्वे भारतीय नागरिकाः। वयं सर्वे भारतदेशस्य गौरवः इति मनसि मत्वा अस्माकं जीवनं धन्यं भवेत् इति उक्त्वा अहं विरामः। वयं विरामः। नमस्ते। धन्यवाद आचार्य। आचार्य अस्मान् मार्गदर्शने जीवनस्य महत्त्वं, गीतायाः महत्त्वं, राष्ट्रस्य अपि महत्त्वं, राज्ञः अपि महत्त्वम् उक्तवान्। अधुना राष्ट्रः नाम किं? राष्ट्रः केवले भूम्याः भागः न वर्तते। वयं सर्वे चिन्तयन्ति राष्ट्रः नाम राष्ट्रपुरुष वर्तते, यस्मिन् भूम्यां सर्वे वीराः वीराङ्गनाः स्वस्य जीवनस्य रक्तस्य अर्पणं कृत्वा यद् राष्ट्रं स्थापितवन्तः तद् अस्माकं राष्ट्रः वर्तते। 7,000 वर्षपूर्वम् एकस्मिन् समये एकदा रामः वनवासं गतवान्। तदा अयोध्यवासी जनाः एकं बहु प्रसिद्धः श्लोकम् उक्तवन्तः। न हि तद्भविता राष्ट्रं यत्र रामो न भूपति, तद्वनं भविता राष्ट्रं यत्र रामो निवसति। नाम यत्र अस्मिन् भूम्यां वा यत्र श्रीरामः वर्तते तद्वनम् अपि राष्ट्रं भवितुं शक्नोति, परन्तु यत्र नगरमपि वर्तते परन्तु रामः न वर्तते तर्हि तद् राष्ट्रं भवितुं न शक्नोति। अधुना चिन्तयतु, 7,000 वर्षपूर्वं राष्ट्रस्य महत्त्वम् उक्तवान्। तेन सह अधुना बहवः क्रान्तिकारी जनाः अपि स्वस्य जीवनस्य बलिदानं कृत्वा अस्मात् स्वातन्त्र्यं दत्तवन्तः।
केवल स्वगृहे उपविशित्वा स्वातन्त्र्यं प्राप्तुं न शक्नुवन्ति। यत् प्रकारेण अस्माकं भारतदेशे बलिदानस्य महत्त्वं वर्तते, भगत सिंह, राजगुरु, सुखदेव तेन समम् अन्यत् अपि बहवः क्रान्तिकारकाः स्वस्य जीवनस्य बलिदानं कृत्वा अस्माकं राष्ट्राय स्वातन्त्र्यं दत्तवन्तः। परन्तु तत्प्रकारेण तेन सह यत् प्रकारेण स्वातन्त्र्यवीर महोदय वर्तते, अन्यत् अपि राष्ट्रपुरुषाः वर्तते, ते जीवनस्य अन्तपर्यन्तं कष्टप्रद जीवनम् आचरणं कुर्वन्ति। परन्तु राष्ट्रस्य कृते मम जीवनम् आवश्यकं वर्तते इति विचारं मनसि कृत्वा स्वस्य जीवनस्य सम्पूर्ण आचरणं वर्तते। अन्तिमसमये स्वातन्त्र्यवीर विनायक दामोदर सावरकर प्रतिज्ञां वा सङ्कल्पं कृतवान्, यदि अहं राष्ट्राय कृते किमपि कर्मं करोमि चेत् एव अहम् अन्नं भक्षयामि, नो चेत् न भक्षयामि। यदा अधुना वृद्धावस्थः जातः महोदयस्य, तदा ते प्रायोपवेशनं कृतवन्तः। यत् प्रकारेण अस्माकं सम्भाजी राज्ञः अपि राजा अपि प्रायोपवेशनं कृतवान्। 17 दिनाङ्कतः 11 दिनाङ्कपर्यन्तं नाम न्यूनात् न्यूनं 370 दिनपर्यन्तं सम्भाजी महाराज महोदय अपि प्रायोपवेशनं कृतवान्। अधुना यत् प्रकारेण एव कुर्वन्ति तदा एव स्वातन्त्र्यं प्राप्तुं शक्नुवन्तः। स्वातन्त्र्यस्य बहु अन्यत् अपि महत्त्वं वर्तते। आगामी कार्यक्रमे वयं सर्वे शृण्मः। अधुना उपस्थित प्रधानाचार्य प्रभाकर अन्नाजी महोदयः, उपस्थित संतोष दादा महोदयः, अन्यत् मान्यवराः अतिथयः, पूजनीय आचार्यगणाः, सह विनयशीलाः छात्राः, सर्वेषां धन्यवादः। अधुना कार्यक्रम सम्पन्नः जातः।